किरीटिनङ्गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहन्तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते किरीटिनङ्गदिनं किरीटिनं गदिनं चक्रहस्तं चक्रहस्तं च मते मेले आघात चक्रहस्तम् इच्छामित्वान् इते मे मेले आघात इच्छामित्वान् मित्वान् इच्छा मित्वान। मित्वान। द्रष्टुमहन् द्रष्टु दधिकर संयुक्ताक्षर त अल्पप्राण मुन्दे थै महाप्राण दीर्घ चरणदकोनेगे ह्रस्व तथैव इच्छामित्वान् द्रष्टुमहन्त तेनैव रूपेण चतुर्भुजेन तेनै ರೂಪೇಡ ಚತುರ್ಭುಜೇನ ಈ ಶಬ್ದದಲ್ಲಿ ಚತುರ್ಭುಜೆ ಈ ರೀತಿ ಮಾಡಬಾರ್ದು ತೂ ದೀರ್ಘ ಮಾಡಬಾರ್ದು ಗಮನಿಸಿ ಈ ಶಬ್ದದಲ್ಲಿ ಚತುರ್ಭುಜೇನದಲ್ಲಿ ಜೇ ದೀರ್ಘ ಚತುರ್ಭುಜೇನ ಸಹಸ್ರಬಾಹೋ ಮೇಲೆ ಆಘಾತ ಬಾಹೋ ಎರಡು ದೀರ್ಘ ಸಹಸ್ರ ಬಾಹೋ ಭವ ಮೂರ್ತೆ ವಿಶ್ವ ವಿ ಮೇಲೆ ಆಘಾತ ಮೂರ್ತೆ ಎರಡು ಅಕ್ಷರ ದೀರ್ಘ ಸಹಸ್ರ ಬಾಹೋ ಭವ ಮೂರ್ತೆ ನೋಡೋಣ ಪೂರ್ತಿ ಶ್ಲೋಕ ಮೂಲಗೀತೆಯ ಪ್ರಕಾರ किरीटिनङ्गदिनञ्चक्रहस्तमिच्छामि त्वान् द्रष्टुमहन्तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो श्रीभगवानुवाच मया प्रसन्ने रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाद्यं यन्मे त्वदन्ये न दृष्टपूर्वम् श्लोककुमदुलु श्रीभगवानुवाच मया प्रसन्नेन मया या दीर्घि नन्तर अद्रे आघात बर मया प्रसन्नेन तवार्जुनेदम् रूपं परन्दर्शितमात्मयोगात् रूपं परं दर्शितमात्म मा दीर्घ मात्मयोगात् रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्त तेजोमयं तेजो एरडु अक्षर दीर्घ मन शब्द विश्वमनन्त विश्वमनन्त वि मते नमले आघात विश्वमनन्त माद्यम् मादीर्घ बरु तेजोमयं विश्वमनन्तमाद्यं यन्मे त्वदन्येन न दृष्टपूर्वं यन्मे त्वदन्येन न दृष्ट ह्रस्व न दृष्टपूर्वं पूदीर्घ यन्मे त्वदन्येन न दृष्टपूर्वम् नोडोणा पूर्तिश्लोका मत्तोमे श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाद्यं यन्मे त्वदन्येन न दृष्टपूर्वम् न वेदयज्ञाध्ययनैर्न दानैर्न एवं रूपः शक्य अहं द्रष्टुं त्वदन्येन कुरु प्रवीर नवेद न ह्रस्व नवेदयज्ञा यज्ञाध्ययनैर्न दानैर्नवेदयज्ञाध्ययनैर्नैनन्तर अर्धरकर नवेदयज्ञाध्ययनैर्मुन्दे न दानैर्न दानैर्न चक्रियाभिर्न न चक्रिया न मते च एडूरस्व च मेले आघात बर न चक्रियाभिर्न भिर्न तपो पो दीर्घ तपोभिरुग्रैः भिरुग्रैः ಆಘಾತ ವಿಸರ್ಗದ ಉಚ್ಚಾರಣೆ ಹಿ ಎಂದು ಬರಬೇಕು ತಪೋಭಿರುಗ್ರೈಹಿ ಲೋಕೆ ರೂಪಶ್ ಇಲ್ಲಿ ಅನುಸ್ವಾರದ ಉಚ್ಚಾರಣೆ ನಾಸಿಕಾವ ರೀತಿ ರೂಪಶ್ ರೂಪಶ್ शक्य शमेले आघात शक्य अहन् अहन् नृलोके नृ नृलोके लोके एरडो दीर्घ एव शक्य अहं नृलोके द्रष्टुं त्वदन्येन प्रवीर द्रष्टुं त्वदन्येण ತ್ವದನ್ ಯೇನ ಎ ದೀರ್ಘ ಮುಂದಿನನ ಹ್ರಸ್ವ ಬರಬೇಕು ದ್ರಷ್ಟುನ್ ತ್ವದನ್ಯೇನ ಕುರು ಪ್ರವೀರ ಕುರುಪ್ ಕುರು ಎರಡು ರಸ್ವ ಮೇಲೆ ಆಘಾತ ಪ್ರವೀರ ವಿದೀರ್ಘ ಕೊನೆಗೆರ ಹಸ್ವ ಕುರು ಪ್ರವೀರ ದ್ರಷ್ಟುನ್ ತ್ವದನ್ಯೇನ ಪ್ರವೀರ ನೋಡೋಣ ಪೂರ್ತಿ ಶ್ಲೋಕ ಮೂಲಗೀತೆಯ ಪ್ರಕಾರ न वेदयज्ञाध्ययनैर्नदानैर्नचक्रियाभिर्नतपोभिरुग्रैः एव अहं द्रष्टुं कुरु प्रवीर